एवं मध्ये तत्र किञ्चित् भङ्गः जातः। अस्तु, तर्हि तत्र सत्वं तु भवत्येव एवं हरिस्फुरति। इदानीं महोदय, उच्यताम्। तत्र सूत्रेषु सर्वाणि वार्तिकानि सन्ति किल? हा, तद् वार्तिकानि कुत्र ग्रन्थेषु स्वीकृतानि? कस्मात् ग्रन्थात् वार्तिकानि स्वीकृतानि इति वा? तत्र वार्तिकग्रन्थः भिन्न एव वर्तते। इदानीं तु सः नोपलभ्यते, परन्तु यानि वार्तिकानि अपेक्षितानि वर्तन्ते अस्माकं, तानि वार्तिकानि भाष्यग्रन्थात् स्वीकृतानि परवर्ति कालिकैः एवं भाष्यात् स्वीकृतानि। नाम यद्वार्तिकं प्रत्याख्यातं तद् न, येन वार्तिकेन किञ्चित् सिद्ध्यति, लक्ष्यं सिद्ध्यति, तादृशं वार्तिकम् अत्र स्वीकृतमस्ति। तेषां सङ्ग्रहः एव तत्र काशिकायां ततः दीक्षितेन इत्यादि रीत्या स्वीकृतम्। अवगतं किल? एवम्। एवम्। इदानीं कुप्वो कप्पौ च कः करोति कः खनति कः खनति कः पचति कः पचति कः फलति कः फलति इति एतावत्पर्यन्तं कुप्वो कप्पौ च इति सूत्रमपि विसर्गसम्बद्धमेव। अतः विसर्गसन्धिप्रकरणे पुनः तदानीय तदपि, यतोहि विसर्गः भवति किल अत्र, तदेव उक्तमासीत्। अतः इदमपि सूत्रम् अत्र उपस्थापितम्। अतः इदानीं पश्यन्तु, सोपदादौ अग्रिमसूत्रमस्ति। सोपदादौ विसर्जनीयस्य सह स्यादपदाद्योः कुप्पोः परयोः इति वर्तते। तर्हि सोपदादौ इत्यत्र सः इति वर्तते किल, सत्त्वविधायकं सूत्रमिदं भवति। विसर्जनीयस्य सः इत्यस्मात् विसर्जनीयस्य इति अनुवर्तते, सः इति अत्र वर्तते एव। अपदादौ इति अस्ति, कुप्पो कप्पो इत्यतः कुप्पोः इत्यनुवर्तते, अतः कुप्पोः परयोः अपदाद्योः इति वर्तते। कुप्पोः परयोः अपदाद्योः किं भवति? अपदाद्योः सत्वं भवति विसर्गस्य सकारः। तर्हि कुत्र भवति कुत्र न भवति इति तत्र नियमः तथा न दृश्यते किल। अतः वार्तिककारः आगत्य कुत्र अस्य सूत्रस्य प्रवृत्तिः इति सूचयति। यथा तत्र प्रथमं वार्तिकमस्ति, पाशकल्पकाम्येषु, पाशकल्पककाम्येषु इति वाच्यं। नाम पाशकल्पककाम्य इत्येतेषु परेषु, एते भवन्ति प्रत्ययाः। तर्हि पदाद्योः कुप्पो अपदाद्योः कुप्पोः इति अस्ति, अपदादौ इति किल। तर्हि अपदाद्योः कुप्पोः परयोः, पदस्य आदौ न स्यात् अयं ककारः, नाम कवर्गीयः कवर्गीयश्च। तत् कथम् इति चेत्, यदा इदानीम् उदाहरणेन स्पष्टं भविष्यति, पाशकल्पककाम्येषु, नाम प्रकृतिप्रत्ययेन निष्पन्नः यः शब्दः भवति, तत्र इदानीं प्रत्ययः उच्यते किल, प्रकृतेः भिन्नं। प्रकृतिः इत्युक्ते प्रातिपदिकं यत्किञ्चित् वा स्वीक्रियते, नाम मूलं यतः प्रत्ययः उत्पद्यते एवं। तर्हि पाश कल्प क काम्य इति एते प्रत्ययाः सन्ति। तर्हि पाशकल्पककाम्येषु इति वाच्यं, नाम विसर्जनीयस्य सह अपदाद्योः कुप्पोः भवति चेत् पाशकल्पक अनन्तरं काम्य। तत्र एते प्रत्ययाः गृहीताः। तत्र पाशप्रत्ययः कः प्रश्नः?
ग ग भ भ इत्येतेषु पुरुषेषु विसर्गस्य अत्र गकार घकार बकार भकार इत्यादिकं यद् वर्तते तत्र तावत् कार्यान्तरं प्राप्नोति एवं तत्र कुप्वोः परयोः इति लिखितं यद्यपि नाम जिह्वामूली उपपद्मानि परन्तु गकार घकार बकार भकार इत्येतेषु परेषु रोः नाम उत्वं भवति हसि च इति एवं नाम हकारात् परत्वेन अस्ति चेत् तादृशरीत्या वर्तते अतः तत्र कार्यान्तरं प्राप्नोति इदानीं रविः गच्छति इति अस्ति इति मन्यताम् तर्हि तत्र रविः गच्छति इत्युक्ते तत्र रविर्गच्छति इत्यादि रीत्या प्रयोगः भवति हम्म? घटो घटः इति तत्र उत्वम् अनन्तरं तत्र आद्गुणः इत्यादिकं क्रियते चेत् तत्र तस्मात् तदेव विसर्जनीयस्य सः इति हरि एव अतः खर्वर्णेषु तत्र किं किम् आयाति ककार खकार पकार पकार इति अतः सर्वत्र न भविष्यति तदेव क्रमः तस्मात् कारणादेव उच्यते गकार घकार बकार भकार इत्येतेषु परेषु कार्यान्तरं प्राप्नोति एवम् अस्ति स्थितिः एवम् अतः सोपदादौ इत्यत्र यः विसर्गः वर्तते किल तर्हि सोपदादौ इत्यत्र विसर्जनीयस्य सः इति अनुवर्तते नाम विसर्जनीयस्य सः इत्यस्मात् विसर्जनीयस्य अनन्तरं सः अत्र वर्तते एव प्रथमान्ततया अपदादौ इति यदस्ति तत्र कुप्वोः इति द्विवचनमस्ति इति कारणात् अपदाद्योः इति उच्यते अपदाद्योः कुप्वोः परयोः इति सप्तमी अस्ति इति कारणात् यथा तत्र अचि परे अत्र द्वित्वम् अस्ति इति कारणात् नाम द्वयमस्ति किल अतः द्विवचनत्वात् कुप्वोः इत्यस्मात् परयोः इति आगतम् तर्हि विसर्जनीयस्य सः स्यात् अपदाद्योः कुप्वोः परयोः तर्हि कुत्र भवति इत्युक्ते सर्वत्र न भवति पाशकल्पककाम्येषु इति वाच्यं नाम पाश इति कल्प इति क इति अनन्तरं काम्य इति इत्येतेषु पदेषु एव तत्र एकैकस्य उदाहरणं कथयति पश्यतु पयस्पाशं पयस्पाशम् इत्यत्र याप्ये पाशप् इति सूत्रेण पाशप्रत्ययः वर्तते याप्ये पाशप् इति पयस्पाशं नाम कुत्सितं पयः नष्टं जातम् अतः कुत्सितं पयः पयस्पाशम् एव सत्यम् अनन्तरं एते सर्वेपि प्रत्ययाः तद्धितप्रत्ययाः एव पाश अनन्तरं कल्पं याप्ये पाशम् इति सूत्रं भवति अनन्तरं यशस्कल्पम् इत्यत्र ईषदसमाप्तौ कल्पं देशीयदेश एवमस्ति किल देशीयदेश अनन्तरं कल्पम् इति एते प्रत्ययाः भवन्ति तत्र ईषदसमाप्तौ तर्हि ईषदसमाप्तं यशः इति ईषदसमाप्तं यशः इति नाम अयम् अवश्यं यशस्वी भवति ईषदसमाप्तं यशः तर्हि तत्र ईषद् यशः वर्तते इति कारणात् ईषद् असमाप्तं यशः तादृश अर्थे अनेन कल्प इति प्रत्ययः उच्यते तर्हि यशस्कल्पं यशस्य कल्पम् अनन्तरं यशस्कम् इदानीम् असमाप्तम् इत्युक्ते पूर्णतां न प्राप्तवान् ईषदसमाप्तौ कल्पदेशीय देशीयरौ इति वर्तते तथा यथा विद्वत्कल्पः इत्युच्यते ईषत् असमाप्तम् एवम् ईषत् असमाप्तं वैदुष्यं यस्य तादृशरीत्या उच्यते
विद्वत्कल्पः इत्युक्ते विद्वान् नास्ति ईशदेव अवशिष्टं वैदुष्यम् इत्यर्थः तद्रीत्या उच्यते। किं तत्र रङ्गप्रिय तत्र वृषुक् किं तत्र वृषक् सन्धा सुमुक् इत्यादीनि उदाहरणानि अस्मिन् सूत्रे सिद्ध्यन्ते वा वृषस्कन्धो वा वृषस्कन्ध हा वृषस्कन्धः स्कन्धः वृषस्कन्धः इत्यत्र किमस्ति वृषस्य स्कन्धः इति स्कन्धः इत्युक्ते शोल्डर् तद् किल वृषस्कन्धः तत्र कन्धः इति नास्ति किल तद्भिन्नं सः विषयः भिन्नः अयं विषयः भिन्नः अत्र विसर्गस्य सत्त्वं षत्वं किं प्राप्नोति इति तद्विषये चर्चा प्रचलति इदानीं वृषस्कन्धः इत्यत्र तु वृषस्य स्कन्धः इत्युच्यते एवं तद्रीत्या तत्र वर्तते अतः पयस्पाशं यशस्कम् इति उत्सार्थे नाम निन्दायां वा अज्ञातार्थे वा स्वार्थे कप्रत्ययः यं भवति तर्हि यशः एव यशस् एवं तर्हि यशस्कम् इति रूपं भविष्यति सर्वत्रापि सत्त्वम् अनन्तरं यशस्काम्यति काम्यच् काम्येषु इति वाच्यम् इति अन्तिमं काम्यच् इति उक्तं अतः काम्यच् प्रत्ययपरे सोमास्कन्दः एवम् इदानीं महोदय हा सोमास्कन्धः इति उदाहरणं तत्पूर्वं मया प्रदर्शितं भोः चाट् किं मध्ये। किं किं सोमास्कन्धः इति तत्र एकम् वर्षस्कन्धः उदाहरणं इति वर्तते वृषस्कन्धः तद् अनन्तरं सोमास्कन्धः सोमास्कन्धः इति वा अत्रापि सोमस्कन्धः इति तद् उदाहरणं सिद्धमेव भोः अत्र स्कन्धशब्दः वर्तते सोमः कन्धः इति नास्ति स्कन्धशब्दः किल सोमास्कन्धः हा सकारः तत्र दीपामहोदय लिखति किल सकारः विसर्गस्य नास्ति अत्र स्कन्धः इत्येव खलु अवगतं वा आम् कन्धः इति शब्दः आमाम् भिन्नः कन्धः इति नास्ति स्कन्धः इति अस्ति तत्र आमाम् सकारः अस्ति किल एवम् अनन्तरम् इदानीं तर्हि पाशकल्पककाम्येष्विति वाच्यम् इति उक्तम् तर्हि एवमुक्ते पुनः एकं वार्तिकं पठति अनव्ययस्य इति वाच्यम् अनव्ययस्य इत्येव वक्तव्यं कुतः प्रातःकल्पं काम्ये रोरे वेति वाच्यम् एतत् सर्वमपि नियमाः नाम सर्वत्र प्रचारणीयः इति नास्ति तर्हि प्रकृते किम् आयातम् अनव्ययस्य इति वाच्यम् एवम् अनन्तरं यथा तत्र प्रातःकल्पम् इत्यादि अनन्तरं काम्ये रोरेवे इति वाच्यं काम्ये परे रोः ऋत्वं यत्र वर्तते तत्रैव सः विषयः भवताम् इदानीम् एकं पदं गृहीत्वा तत्पदं किमिति प्रत्ययः क्रियते इति कथं ज्ञातव्यम् इति प्रत्ययः यः भवति इदानीं कल्प इति प्रत्ययः वर्तते क इति प्रत्ययः अस्ति इत्यादि रीत्या यद्वर्तते किल
पाठात् तेषां प्रत्ययत्वं ज्ञायते प्रत्ययाधिकारे पठति तथा तत्र अनव्ययस्य इत्येव वक्तव्यम् इति उक्तम्। अनन्तरं काम्येरोरेव काम्ये परे काम्य चिति प्रत्ययः भवति किल तत्र काम्यप्रत्यये परे तु रोः एव स्यात् नाम ससुषोरुः इत्यनेन यद् उक्तम् आयाति एवं ततः तस्य वक्तव्यं काम्ये रोरेवेति वाच्यं तेन नेह गीः काम्यति इदानीं पश्यन्तु गीः काम्यति इत्यत्र गिरमात्मना इच्छति इत्यत्र काम्यजाति सर्वं पूर्ववत् भवति परन्तु गृनिगरणे इति धातोः पिप्रत्ययः क्रियते चेत् रेद इद्धातौ इति इत्वेरपरत्वे रेत इद्धातु इति इत्वेरपरत्वे रेफस्य विसर्गः क्रियते तस्य च रुस्थानिकत्वाभावात् न सत्वम् एवं रेफस्य विसर्गः क्रियते तथा च रुस्थानिकत्वाभावात् तत्र सत्वं नास्ति किन्तु कुप्वोः इति तु भवत्येव इत्यर्थम् उक्तवन्तः इदानीं तत्र पीपीटी द्वारा एकवारम् इदानीं तत्र पीपीटी मध्ये सर्वम् आगच्छति किल प्रदर्शयामि पश्यन्तु प्रथमं सूत्रं प्रदर्शितमासीत् नाम अस्माकं विसर्जनीयस्य उदाहरणं भवति विष्णुस्त्रात इति नाम कथमस्ति विष्णुस्त्रात इति विष्णुस्त्रात इत्यत्र अनेन सूत्रेण इत्यत्र सत्वं भविष्यति भवति चेत् विष्णुस्सु त्राता इति अत्र मिलति विष्णुस्त्राता इति रूपम् सूत्रं वर्तते शर्परे विसर्जनीयम् शर्परे विसर्जनीयः अत्र सूत्रे शर्परे इति अस्ति सर्वसामयोः इतः खर् इति अनुवर्तते अवसानः नानुवर्तते एवं सर्वसामयोः विसर्जनीयः इत्यतः शर्परे विसर्जनीयः तर्हि शर्परे खरि विसर्जनीयः भवति कस्य विसर्जनीयस्य तर्हि अत्र विसर्जनीयस्य सः इत्यस्मात् सूत्रात् केवलं विसर्जनीयस्य इत्यनुवर्तते अनन्तरं शर्परे खरि तर्हि खर् इति
षर्परः यस्मात् उदाहरणे प्रदर्शयामि से कथम् उदाहरणमस्ति इत्युक्ते कः नाम तत्तु तथा वर्तते विसर्जनस्य इति वर्तते एकमेव स्वरूपं विवित्य लिखितं भवतां ज्ञानार्थं नाम तकारः वर्तते प्लस् ककारः वर्तते एवं तर्हि एतादृशस्थले अनन्तरं घनाघनक्षोभः घनः क्षोभः घनाघनः क्षोभः वर्तते तर्हि अत्र क्षोभः इत्यत्र पश्यन्तु घनाघनः इति अस्ति किल घनाघनः इत्येतदनन्तरं क्ष इति भवति तर्हि एतादृशस्थलेषु अत्र तु विसर्गस्य किं प्राप्नोति विश्वमूल्यम् अत्र तावत् कः इत्यस्ति किल अत्र अयं शर्परः खर् भवति नाम शर्परः सरुः एवं भवति शर्परः यस्मात् तादृशं शरि एवं तर्हि शर्परे खरि विसर्जनीयस्य इति अर्थः आगच्छति इत्यत्र उभयत्रापि यथा यथं सत्त्वं जिह्वामूल्यश्च न भवतः अत्र तु विसर्जनीयस्य सः इति न भवति नाम अत्र अयं विसर्गः यः वर्तते विसर्गस्य खरि भवति अनन्तरम् अत्रापि घनाघनः इत्यत्र यः विसर्गः तस्यापि खर्वर्णः अयं भवति इति परन्तु विशेष्य तत्र विशेषणं दत्तं खर्परे शरि इति वर्तते अनन्तरम् अस्ति वा शरि इत्यस्मिन् सूत्रे विसर्जनीयस्य सः विसर्जनीयस्य इति वर्तते विसर्जनीयस्य इति अनुवर्तते अनन्तरं सर्वसामान्य विसर्जनीयः इत्यतः सोरि शर्परे विसर्जनीयः शर्परे विसर्जनीयः इत्यस्मात् विसर्जनीयः अनुवर्तते शर्परे नानुवर्तते तर्हि विसर्जनीयः भवति विकल्पेन वाति शरीपरे उदाहरणं हरिः शेते अत्र तावत् आदौ विसर्गस्य प्राप्ते प्रथमं तावत् वाशरी इत्यनेन विसर्गस्य विसर्ग एव यदा न विसर्गविधिः तदा हरि
हरिष्येते इत्यत्र चुत्वम् त्वेन कारस्य कारः भवति एवं तेन हरिष्येते इत्यपि अनन्तरं हरिष्यते हरिष्यते इति द्वयं जातं विसर्गस्य विसर्गः भवति चेत् इदं रूपं यदा विसर्गविधिः न प्रवर्तते तर्हि सत्त्वं विधाय तस्य शकारः हरिष्यते अनन्तरं वार्तिकमस्ति खर् परे खर् परः यस्मात् तादृश खर् परे शरि खर् परे शरि वा विसर्गलोपो इति वार्तिकम् फलं किं रामः भ्राता एवमस्ति स्थितिः अनन्तरं स्थाता इत्यत्र पश्यन्तु खर् भवति अयं थकारः खर् परः शर् भवति सकारः खर् परः यस्मात् सकारात् तादृशः अतः एतादृशरीत्या उपद्वयमपि सिद्ध्यति एवं हरिस्फुरति नाम इदानीम् एतत् जातं किल रामस्थाता इति एकं रूपं रामः स्थाता इति जातं पक्षे विसर्गे सत्त्वे च नाम अयं सकारः किल पक्षे विसर्गे सत्त्वे च त्रैरूप्यं नाम इदानीं रामस्सु इदमपि भविष्यति इतोपि एकं रूपं भविष्यति रामस्थाता इति एकं रूपं तर्हि रामस्थाता इति एकं रामः स्थाता इति द्वितीयं रामस्थाता इति तृतीयं रूपं भवति हरिस्फुरति हरिस्फुरति पक्षे विसर्गे सत्त्वे च त्रैरूप्यं यत्र त्रीणि रूपाणि आगतानि अनन्तरं पुनः तादृशं सूत्रम् आनयति उप्पो अप्पौ च कः करोति कः पचति कः खनति कः पचति कः पचति कः फलति कः फलति इति प्रवर्तते किल तत्र चादु विसर्गः जायते अनन्तरं सोपदादौ अग्रिमसूत्रमस्ति इदं तु सोपदादौ इति अस्मिन् सूत्रे सोपदादौ इत्यत्र अपदादौ अत्रैव अस्ति सः इत्यपि अस्ति तर्हि कस्य स्थाने इत्युक्ते विसर्जनीयस्य सः भवति अपदाद्योः ओः पर्योः विसर्जनीयस्य स्यात् अपदाद्योः कुप्पोः पर्योः एवं रूपेण वर्तते तत्र विसर्जनीयस्य सः स्यात् इत्यर्थः वर्णितः किल विसर्जनीयस्य सः स्यात् अपवाद्योः कुप्पोः परयोः अपदाद्योः कुप्पोः परयोः इति वर्तते एवम् अतः अत्र कुप्पोः इति अनुवर्तते कुप्पोः इति अनुवर्तते कुप्पो
एतस्मात् सूत्रात् कुप्पोः इति अनुवर्तते। कुप्पोः परयोः इत्यस्य अतः कुप्पोः इति अनुवर्तते, अन्यः सर्वं नानुवर्तते। अतः विसर्जनीयस्य इत्युक्ते विसर्जनीयस्य सः इति ततः विसर्जनीयस्य इति ततः अनुक्तं। तर्हि विसर्जनीयस्य सः इति प्रथमान्तमस्ति एव अत्र। तर्हि विसर्जनीयस्य सः भवति अपदाद्योः। इत्युक्ते कुप्पो इति नाम पदार्थद्वयं किल, कवर्गः प्रवर्गस्य। अतः द्विवचनमस्ति इति हेतोः पदादौ इति अपदादौ इति यद्वर्तते तस्यापि विपरिणामः भवति अपदाद्योः कुप्वोः नाम कवर्गप्रवर्गयोः इति एतादृशरीत्या अत्र अर्थः सिद्ध्यति। ततः उदाहरणं नाम वार्तिकं पठति। पाशकल्पककाम्येष्विति वाच्यं पयस्पाशं यशस्कल्पं यशस्काम्यति इत्यादिरीत्या। नाम चत्वारः प्रत्ययाः पठिताः। नाम सोपदादौ इति सूत्रेण यत् कार्यं जायते, नाम विसर्जनीयस्य सः अपदाद्योः कुप्वोपर्योः इति यत् कार्यं भवति तद्विषये स्मारयति। पाश कल्प पाश कल्प काम्य काम्यच्च इति वर्तते। पयस्पाशम् इत्यादिकमस्ति। पयस्पाशं पयस्पाशं यशस्कल्पं यशस्कं यशस्काम्यति। अत्र केवलं सत्वं विधीयते सर्वत्रापि। अनन्तरम् अनव्ययस्य इति वाच्यम्। अनव्ययस्य नाम सोपदादौ इति यः विधिः वर्तते सः अव्ययविसर्गस्य न भवति इति। अव्ययविसर्गस्य न भवति। अत्र अन्यानि उदाहरणानि यानि सन्ति भवन्तः पश्यन्तु एकैकस्य नाम चतुर्णामपि। अनन्तरम् अनव्ययस्य इति वाच्यम्। नाम सोपदादौ इत्यनेन विधीयमानं यत् कार्यं भवति तद् अनव्ययस्य न वक्तव्यम्। यथा प्रातः कल्पम् एवं यत्र निन्दा तत्रैव इदं वक्तव्यम्। अनव्ययस्य इति वाच्यं प्रातः कल्पम्। अनन्तरं काम्ये रोरेवेति। पुनः तद् नियमसङ्कोचं करोति। काम्ये रोः एव इति वाच्यं। रोः एव रोरेव रोरेवेति वाच्यम् इति वर्तते। तत्र उदाहरणं किं दत्तम् अनव्ययस्य इति वाच्यं प्रातः कल्पम्। प्रातः कल्पम्। प्रातः इति अव्ययं किल, तर्हि अत्र एवं भवति प्रातर् इति वर्तते, तस्य विसर्गः जातः। तर्हि प्रातः इदम् अव्ययं भवति किल, अव्ययस्य इति वक्तव्यं। पुनः काम्येरोरेवेति वाच्यम् इति कृत्वा तेन किं फलम् इत्युक्ते गीः काम्यति काम्यति। तत्र पश्यन्तु गीः इत्यत्र यः विसर्गः वर्तते ततः परत्वेन भवति अयं वर्णः किल, एवं वर्णः भवति काम्यति इति सिद्ध्यति। एवं रूपेण वर्तते। अनन्तरं काम्ये रोरेवेति वाच्यं नेह काम्यति। अवगतं किल?
अवगतं किल? अस्तु तर्हि पुनः श्वः मिलामः। धन्यवादः महोदय।